इदानीम् अस्माकं गुरुचरणाः पूर्णप्रज्ञविद्यापीठस्य प्रांशुपालाः डॉक्टर एच सत्यनारायणाचार्याः समागताः। आचार्याणाम् आगमनम् अहं प्रार्थितवान् वस्तुतः आचार्याः आगच्छन्तु इति, परन्तु तेषां कार्यभारः भवति इति कृत्वा कदा आगच्छन्ति इति अहं वक्तुं न शक्नोमि, परन्तु आगच्छामि इति उक्तवन्तः। वस्तुतः एते च आचार्याः एव माम् उद्धृतवन्तः इति अहं वक्तुं शक्नोमि। यतोहि अहं पूर्णप्रज्ञविद्यापीठे यदा आसं तदा एतेषां पाठः मम साक्षात् नासीत्। 6 वर्षपर्यन्तमपि एतेषां पाठः नासीत्। किमर्थमिति चेत् ये बलिष्ठाः भवन्ति ते स्वामिपादानां समीपे गत्वा अस्माकं प्रति एतेषां पाठः भवतु इति उक्त्वा बलिष्ठाः गत्वा तथा वदन्ति स्म। तेषामेव आचार्याणां पाठः भवति, वयं तु न बलिष्ठाः, अतः कदाचिदपि अस्माकं पाठः एव नाभवत्। एकदा अवकाशः जातः, आचार्याः मध्याह्ने उपनिषत्पाठं कुर्वन्ति इति ज्ञातवान्। तदारभ्य अस्तु साक्षात् पाठः नाम पाठ्यक्रमे यः अस्ति तस्य पाठः न भवति चेदपि पाठ्य बहिरूपेण उपनिषत्पाठं शृणोमि इति अहं निश्चयं कृतवान्। सः निश्चयः एव मम जीवने बहु अत्यमूल्यः निश्चयः। तदारभ्य 6 वर्षाणि यावत् अहम् ईशकेन कथा इत्यादि प्रायः 9 उपनिषदाम् अध्ययनम् आचार्याणां सकाशे कृतवान्। तेषां प्रतिदिनं तेषां वाण्या अहं सर्वं ज्ञानं प्राप्तवान्। अतः यज्ञानं मया प्राप्तं तत् तेषाम् अनुग्रहेणेव इति अहं वक्तुं शक्नोमि। अहं कदाचिदपि इदानीमपि मम बहु भाषणं न करोमि तैः सह, तद् भीतिः भवति, अतः किञ्चिदेव भाषणं करोमि सर्वदा। परन्तु इदानीं तैः यत् ज्ञानं प्रदत्तं तद् इदानीं मया अन्येषां कृतेपि दातव्यमिति, अन्यस्मै कृतेपि दातव्यमिति विचिन्त्य मया इदं कार्यं प्रारब्धं वर्तते। अतः तादृशाः आचार्याः अद्य समागतवन्तः। अहं किञ्चित् श्रुतवान्, भवन्तः अपि तस्मिन्नपि तौपि किञ्चित् श्रोतुं शक्नुवन्ति। आचार्याः द्वित्रिवाक्यानि अस्माकं शिष्यान् उद्दिश्य परम्परया तेपि गुरवः एव, भवतां सर्वेणामपि ते गुरवः एव, अतः आचार्याः किञ्चित् अस्मान् उद्दिश्य बोधयन्ति इति नमः सर्वेभ्यः, नमः सभायै, नमोऽत्र परीक्षकेभ्यः। अयं श्रीनिधि प्याटी सत्यनारायणाचार्यस्य शिष्यः अहमस्मि इति यदा वदति मम तदा गर्वः भवति। गुरुः यत् पाठयति तत् तथैव केचन स्वीकुर्वन्ति, ते युक्ताः शिष्याः। यतः यत् पाठयति तत् न स्वीकुर्वन्ति अनेके शिष्याः, तेभ्यः अयं गरिष्ठः खलु, अयं गरीयान्। गुरुदत्तं शास्त्रं गुरुदत्तां विद्याञ्च शिरसि संस्थाप्य हृदये संस्थाप्य मननं कृत्वा गुरुः विद्याद्वयं दत्तवान् चेत् तस्य आधिक्यं यः सम्पादयति पादं शिष्यः स्वमेधया इति क्रमेण स्वमेधाशक्त्या यः विद्यायाः उत्कर्षं स्वयं प्राप्नोति सः वस्तुतः गरिष्ठः शिष्यः भवति। गुरोः गुरुः इति तस्य नाम। अयमस्ति श्रीनिधिः तादृशः। गुरुसकाशात् यत् प्राप्तं तस्य वितरणं करोति। विद्यायाः वितरणमेव विद्यायाः पोषणं। विद्यां सम्प्राप्य अत्रैव विद्या यदि संरक्ष्यते, विद्यायां यस्य लोभः भवति तस्य विद्या नश्यते। विद्यायाः लोभो नाम कः? प्राप्तायाः विद्यायाः निरन्तरं वितरणं। तेन च पुण्यप्राप्तिरपि भवति, विद्यायाः विस्तृतिरपि भवति। श्रीनिधौ
अयम् एकः विशेषः अस्ति। कः? आधुनिकतन्त्रज्ञानम् उपयुज्य विद्यायाः प्रसारणम्। विद्वांसः कालातीताः न भवेयुः, कालबाधिताश्च न भवेयुः। ते कालानुगुणं स्वस्य वर्धनं कुर्युः, कालानुगुणं स्वयमपि प्रवर्तेयुः। अस्मिन् एतद्दृश्यते। स्वस्य अध्ययनकाले एव सः यदा गणकयन्त्रस्य विशिष्य प्रसारः देशे दृश्यमानः आसीत् तदा एव गणकयन्त्रविषये आसक्तः। सम्प्रति अस्माकं विष्णुतत्त्वनिर्णयवर्णने भवन्तः जानन्ति वर्णानां नित्यत्वं, वर्णाः ध्वनिव्यङ्ग्याः, वर्णाः सर्वगताः, सर्वगतानां वर्णानां व्यञ्जनं केवलं ध्वनिना नाभसेन गुणेन भवति इत्यादि। वर्णाः सर्वगताश्चेत् अत्र उच्यमानः यत्र कुत्रापि विद्यमानः भवेत्, सागरम् उल्लङ्घ्यापि, सागरोल्लङ्घनं कृत्वा ततः परमपि अत्रोक्ताः वर्णाः व्यक्ताः भवेयुः। एतदानुगुण्येन आधुनिकयन्त्राणि सन्ति। अतः अत्रायं पाठयन् देशान्तरेपि शिष्यान् स्वीचकार। अतः एतस्य शिष्याः न केवलं भरतखण्डे वर्तन्ते, जम्बूद्वीपे वर्तन्ते। तथा ते च छात्राः न केवलम् अत्र प्रत्यक्षं भवन्ति, ते तु अन्तर्जालमाध्यमेन, इंटरनेट माध्यमेनापि ते दृश्याः भवन्ति। अतः गतदिवसे बहुशः तथा परीक्षा जाता। अद्य तु प्रत्यक्षं परीक्षा सम्पत्स्यते। परीक्षा श्रुता मया। अत्र सामान्यतः एवं क्रमः अस्ति खलु, स्थालीपुलाकन्यायः इति। यत्र एकमन्नं दृष्ट्वा सर्वमिदम् इदानीं श्रुतं, सुश्रुतं, न श्रुस्तु श्रुतं न सुश्रुतं जातम् इति यथा निश्चीयते, तद्वदत्र इदानीं त्रयाणां विष्णुसहस्रनामसु एकस्य श्लोकस्य तथा विष्णुतत्त्वविनिर्णयः उभयस्यापि अत्यन्तं निकटसम्बन्धः। ग्रन्थद्वयमत्र स्वीकृतमिति महत् प्रमोदस्थानमिदं। यतः विष्णुसहस्रनाम प्रत्यहं पठनीयं इति श्रीमध्वगुरोः आदेशः वर्तते। वैष्णवं कृष्णगीता च ज्ञेयं पाठ्यं च तद्वयम् इति आचार्यस्य आदेशः। तस्य अर्थज्ञेयम् इत्यपि उक्तं, तस्य अर्थज्ञानमपि अपेक्षितमिति। यावत्पर्यन्तं शब्दस्वरूपज्ञानं न भवति तावत्पर्यन्तम् अर्थज्ञानगमनमेव अशक्यं। किमुत इति कैमुत्यं तत्र। अतः शब्दस्वरूपज्ञानं प्रथमम्। अर्थं बुद्ध्वा शब्दरचना इत्यस्ति। अर्थज्ञानं तु मनुष्यस्य अस्त्येव, परन्तु संस्कृतस्य शब्दज्ञानेनैव अर्थज्ञानं भवेत् इति संस्कृतभाषायाः वैशिष्ट्यम्। एतदर्थं शब्दज्ञानार्थं विष्णुसहस्रनाम स्वीकृतं, न तु अथापि रामशब्देन आरेभे इति रामशब्दस्य महत्ता तथा वर्तते। अत्र तु विष्णुसहस्रनाम स्वीकृतमस्ति। विष्णुतत्त्वविनिर्णयस्तु इत्थं विष्णुः इति विष्णुस्वरूपं विष्णुसृष्टस्य क्षराक्षरात्मकस्य समग्रस्य प्रपञ्चस्य स्वरूपनिर्णयात्मकः श्रीमन्मध्वाचार्यस्य विशिष्य ग्रन्थः यत्र व्याख्या टीकाकृत्पादेन विरचिता अणुसुधा इति व्यवह्रियते। तादृशः ग्रन्थः अपि स्वयं जीर्य उज्जीर्य नाम तस्य जीर्णतां सम्पाद्य शिष्याः अनुवदन्ति इत्येतत् महत् प्रमोदस्थानमस्ति। यतः एकस्मिन् विद्यापीठे गुरुकुले कश्चन अध्ययनपद्धतिविशेषः काचन अध्ययनपद्धतिः भवति काचन। तेन तु विशिष्य ज्ञानं संस्कृतभाषायाः सारल्यं, संस्कृतभाषायां प्रभुत्वं सम्पादयितुं शक्यते। परन्तु एतादृश पाठव्यवहारे अपि शिष्याः संस्कृतभाषायां सामर्थ्यम्, अहं संस्कृते भाषे इत्येवं सङ्कल्पं कुर्वन्ति खलु। संस्कृतभाषायां भवन्तु नाम दोषाः, गच्छतः स्खलनं क्वापि इत्यस्ति, स्खालित्यं भवेत्। अथापि स्खालित्यं न्यूनं स्यात्, सम्यक्ता आधिक्येन स्यात्। तथा इदानीम् अत्र दृश्यते। स्खालित्यम् अत्यन्तं न्यूनमस्ति, संस्कृतभाषायां प्रभुत्वम् आधिक्यं दृश्यते। एतादृशी स्थितिः तस्यैव अध्यापकस्य सम्पादयितुं शक्या यः अध्यापकः नियमेन स्यात्, शिस्तु सुस्तु न स्यात्। सः नियमः, कश्चन नियमः अध्यापके स्यात् चेदेव एतादृशी व्यवस्था सम्पादयितुं शक्या। अतः अयं श्रीनिधिः स्वयं नियमबद्धः काले पाठम् आरभते।
केचन 9वादने पाठः इत्युक्ते 10वादने निद्रां कुर्वन्ति। एवं न स्यात्, काले पाठारम्भः, अपि च यद् अधीतं तत् उपस्थापयन्तु, पुनर्वदन्तु इति पुनः वाचयति। अनेके शिष्याः तत एव पलायन्ते। अहं श्रीनिधिपाठी महोदयस्य पाठं शृणुयाम्, अहं तस्य शिष्यः भवितुमर्हामि, सत्यानाश्चर्ये भवामि इति केचन चिन्तयन्ति। परन्तु एषः येषु शक्ताः भवन्ति तान् एव स्वीकृत्य, ये अशक्ताः तेषामपि तत्र व्युत्पत्तिं, तत्र आसक्तिं, रुचिं च उत्पाद्य पाठयति इत्येतत् महत् प्रमोदस्थानं वर्धताम् अभिवर्धते।